अस्याम् ईपीजी पाठशालायां तत्र भवतां सुस्वागतम्। प्रेम कुमार शर्माभिधेयोऽहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य ज्योतिष विभागे आचार्योऽस्मि। अस्मिन् पाठ्यांशे भवन्तः ज्योतिषशास्त्रस्य स्वरूप प्रतिपादनपूर्वकं ज्योतिषशास्त्रे वराहमिहिरस्य व्यक्तित्वं कर्तृत्वं च इति विषयम् अधिकृत्य अध्ययनं करिष्यन्ति। तत्र सर्वप्रथमं किं नाम ज्योतिषशास्त्रम् इति तावदुच्यते। ज्योतिषां ग्रहनक्षत्राणां गतिम् अधिकृत्य कृतं शास्त्रं ज्योतिषशास्त्रम् इत्युच्यते। वैदिक कालात् वेदांग कालं यावत् ज्योतिषशास्त्रं संहितारूपेण आसीत्। वराहमिहिरात् पश्चाद्वर्तिभिः ज्योतिर्विद्भिः ज्योतिषशास्त्रमिदं त्रिस्कन्धात्मकं पञ्चस्कन्धात्मकं वा प्रतिपादितं। वेदस्य शिक्षा, कल्पो, व्याकरणं, निरुक्तं, छन्दः शास्त्रं, ज्योतिषं चेति षडङ्गानि सन्ति। एतेष्वङ्गेषु व्याकरणं मुखं, ज्योतिषं चक्षुषी, श्रोत्रं निरुक्तं, कल्पः करौ, शिक्षा नासिका, पादपद्मद्वयं, छन्दः शास्त्रम् इत्युक्तं। यथा उक्तं भास्कराचार्येण। शब्दशास्त्रं मुखं, ज्योतिषं चक्षुषी, श्रोत्रमुक्तं निरुक्तं च कल्पः करौ, या तु शिक्षास्य वेदस्य सा नासिका, पादपद्मद्वयं, छन्द आद्यैर्बुधै। वैदिक काले यथा काले यज्ञसम्पादनार्थं ज्योतिषशास्त्रस्य प्रवर्तनं जातं। यथा उक्तं लघ्धेन वेदा हि यज्ञार्थमभिप्रवृत्तः कालानुपूर्व्या विहिताश्च यज्ञः तस्मादिदं कालविधानशास्त्रं यो ज्योतिषं वेद स वेद यज्ञान्। कश्यपवचनानुसारेण एते अष्टादशाचार्याः ज्योतिषशास्त्रस्य प्रवर्तकाः सन्ति। यथा सूर्यः पितामहो व्यासो, वसिष्ठो अत्रिः पराशरः, कश्यपो नारदो गर्गो, मरीचिर्मनुरङ्गिरः, रोमशः पौलिशश्चैव, च्यवनो यवनो भृगुः, शौनको अष्टादशाश्चैते ज्योतिषशास्त्रप्रवर्तकाः। नारदसंहितानुसारेणैते अष्टादश गम्भीरा ज्योतिषशास्त्रप्रवर्तकाः कथिताः। ब्रह्माचार्यो वसिष्ठोऽत्रिर्मनुः पौलस्त्य रोमशौ, मरीचिरङ्गिरा व्यासो, नारदः शौनको भृगुः, च्यवनो यवनो गर्गः, कश्यपश्च पराशरः, अष्टादशैते गम्भीरा ज्योतिषशास्त्रप्रवर्तकाः। अनेन प्रकारेण प्राचीनमुनिपरम्परायां ज्योतिषशास्त्रस्य अष्टादश प्रवर्तकाः प्रतिपादिताः। एतैश्चाचार्यैस्तत्तत्काले प्रायशः संहितारूपेण ज्योतिषशास्त्रस्य प्रवर्तनं कृतं। विभिन्नभिन्नसंहितासु प्रतिपादितेष्वष्टादश प्रवर्तकेषु यत्र तत्र नामभेदोऽपि वर्तते। नामभेदस्य कारणं विभिन्नसंहितानां रचनायाः कालभेदोऽनुपातुं शक्यते। कालबाहुल्योद्भूतमन्तरं सिद्धान्तग्रन्थेषु ग्रहचारादिके सर्वाधिकं समापतते। यथा हि आचार्य लोकमणिदाहालेन भारतीय ज्योतिषशास्त्रस्येतिहासे ज्योतिषस्य सिद्धान्तस्कन्धे सूर्यसिद्धान्तविवेचने प्रतिपादितं यत् सूर्यसिद्धान्तोऽपि त्रिविधः स्मर्यते। यत्र तत्र तत्रैक आर्ष पैतामह वासिष्ठ समकालिको, द्वितीयस्तु वराहमिहिरेण पंचसिद्धान्तिकायां वैशद्येन व्याख्यातस्तृतीयश्चार्वाचीनः सूर्यसिद्धान्ताख्यग्रन्थे प्रस्तुतः। अर्वाचीनः सूर्यसिद्धान्ताख्यो ग्रन्थः मया सर्वसंवादरूपो यदुपलभ्यते अस्याधिकांशभागः नारदपुराणे तु उपलभ्यते, किन्तु वराहमिहिरस्य पंचसिद्धान्तिकायामस्य कोऽप्यंशो नोपलभ्यते। वराहमिहिरात् पश्चाद्वर्ति सिद्धान्तज्ञो ब्रह्मगुप्तो मयमपि गणिताचार्येषु गणयति। अतो मया सुरसंवादरूपस्य सूर्यसिद्धान्तस्य ब्रह्मगुप्तप्रागवर्तित्वं सिद्ध्यति।
मयासुरसंवादरूपे सूर्यसिद्धान्ते तत्पूर्ववर्ति सौरसिद्धान्तस्य ग्रहचारादिके कालबाहुल्योद्भूतमन्तरमवज्ञायैव तस्यार्वाचीनतया व्याख्यानस्य महत्त्वं प्रतिपादितं। यथा शास्त्रमाद्यं तदेवेदं यत्पूर्वं प्राह भास्करः युगानां परिवर्तेन कालभेदोऽत्र केवलः। आर्यभटाद् वराहमिहिराच्च पूर्वं मुनिरग्धेन वेदाङ्गज्योतिषे सिद्धान्तस्य मूलभूतसिद्धान्तानां विवेचनं कृतम्। अतः स्पष्टमिदं यद् वेदाङ्गकालं यावत् सिद्धान्तस्य पृथग्रूपेणास्तित्वं जातम्। आर्यभटेन यत्पिण्डे तद्ब्रह्माण्डे इति वैदिकदर्शनसिद्धान्तानुसारं प्राणेनैति कलाम्भुः इति सिद्धान्तेन प्रतिपादितं यत् भूर्मनुष्यस्य प्राणतुल्यकालेनैककलातुल्यप्रदेशं गच्छति। अनेन सिद्धान्तेन तेन भूभ्रमणसिद्धान्तः प्रतिपादितः। यथा अनुलोमगतिर्नौस्थः पश्चात्यचलं विलोमगं यद्वत् अचलानि भानि तद्वत् समपश्चिमगानि लङ्कायाम्। आर्यभटेन भूभ्रमणसिद्धान्तेनानेन प्रतिपादितं यद् यथा लङ्कायामनुलोमगतिर्नौस्थितः कोऽपि मनुष्यो चलस्थितवृक्षादिपदार्थान् विलोमगतं पश्यति तथैवाचलानि नक्षत्राणि समानगत्या पश्चिमदिशि गतानि पश्यति। अनेन प्रकारेण क्रैष्टाब्दीय पञ्चमशताब्द्याम् आर्यभटेन ग्रहचारसिद्धान्तानां स्पष्टमुपाख्यानं विधाय भूभ्रमणसिद्धान्त उपस्थापितः। पश्चाद्वर्तिभिश्च पाश्चात्यैः तदनुसृतम्। आचार्यवराहमिहिरेण स्वकाले ज्योतिषशास्त्रस्योपजीव्यग्रन्थानां सम्यगालोडनं विधायास्य त्रयः स्कन्धः प्रतिपादितः। यथा ज्योतिषशास्त्रमनेकभेदविषयं स्कन्धत्रयाधिष्ठितं तत्कार्ष्ण्योपन्यस्य नाम मुनिभिः संकीर्त्यते संहिता। स्कन्धेऽस्मिन् या ग्रहगतिस्तन्त्राभिधानस्त्वसौ होरान्योऽङ्गविनश्चयश्च कथितः स्कन्धस्तृतीयोपरः। यत्र सम्पूर्णरूपेण स्कन्धत्रयाधिष्ठितशाखाप्रशाखादिभिः विविधविधमार्गैः समष्टिगतफलस्य विवेचनं भवति तत् संहिताग्रन्थः कथ्यते। संहिताग्रन्थेषु नारदसंहिता वसिष्ठसंहिता लोमशसंहितादयो मुनिभिः रचिताः ग्रन्थाः अथ च वराहमिहिरविरचिता बृहत्संहिता तदनन्तरं भद्रबाहुसंहिता अद्भुतसागरप्रभृतयो प्रमुखाः सिद्धान्तग्रन्थाः उपलभ्यन्ते। संहिताग्रन्थेषु बृहत्संहितायाः प्रमुखं स्थानं वर्तते। यत्र ग्रह गति स्थिति मित्यादीनां विवेचनं विधीयते तत् सिद्धान्तस्कन्धः कथ्यते। सिद्धान्तस्कन्धेऽपि सिद्धान्ततन्त्रकरणभेदैस्त्रिविधः। सृष्ट्यादिर्यद्ग्रहज्ञानं सिद्धान्तः स उदाहृतः इत्युक्तेः सिद्धान्तग्रन्थेषु सृष्ट्यादितः कल्पादितो वा ग्रहगणितं भवति। सिद्धान्तग्रन्थेषु मयासुरसंवादरूपः सूर्यसिद्धान्तः ब्रह्मगुप्तस्य ब्राह्मस्फुटसिद्धान्तः भास्कराचार्यस्य सिद्धान्तशिरोमणिः मुनीश्वरस्य सिद्धान्तसार्वभौमः भट्टकमलाकरस्य सिद्धान्ततत्त्वविवेकः इत्येते प्रमुखाः सिद्धान्तग्रन्थाः सन्ति। युगादितो यत्र ग्रहज्ञानं तन्त्रं तन्निगद्यते इत्युक्तेः यत्र युगादितो ग्रहगणितं विधीयते तत् तन्त्रसंज्ञकं भवति। तन्त्रग्रन्थेषु आर्यभटस्य आर्यभटीयं तन्त्रं सुप्रसिद्धमस्ति। शकाद्यत्र ग्रहज्ञानं करणं तत्प्रकीर्तितम् इत्युक्तेः यत्राभीष्टशकाब्दतो ग्रहज्ञानं विधीयते तत्करणम् इत्यभिधीयते। करणग्रन्थेषु ग्रहलाघवं केतकीग्रहगणितं सर्वानन्दकरणम् इत्येते ग्रन्थाः सुप्रसिद्धाः सन्ति। यत्र जातकस्य जन्माङ्गानुसारेण तस्य जीवने घटिष्यमाणानां घटनानां साङ्गोपाङ्ग व्यक्तिगतफलविवेचनं विधीयते तत् होरास्कन्धः कथ्यते। होरास्कन्धोऽपि होराशास्त्रप्रश्नशास्त्रभेदाभ्यां द्विविधः। होरास्कन्धे महर्षिपराशरस्य बृहत्पराशरहोराशास्त्रं लघुपाराशरी च जैमिनीसूत्रं बृहज्जातकं लघुजातकं सारावली जातकपद्धतिः सर्वार्थचिन्तामणिः जातकपारिजातः जातकतत्त्वं कैशवीयजातकपद्धतिः
जातकालङ्कारः भावप्रकाशः भावकुतूहलं फलदीपिका जातकाभरणं होराशास्त्रान्तर्गतप्रमुखाः ग्रन्थाः सन्ति। प्रश्नग्रन्थेषु दैवज्ञवल्लभा प्रश्नज्ञानं षड्पञ्चाशिका प्रश्नमार्गः भुवनदीपकम् इत्यादयः प्रसिद्धाः ग्रन्थाः सन्ति। केषाञ्चिदाचार्याणां मतैः केरलीं शकुनं च सम्मिल्य ज्योतिषशास्त्रं पञ्चस्कन्धात्मकं वर्तते। यथा पञ्चस्कन्धमिदं शास्त्रं होरागणितसंहिताः केरलिः शकुनश्चेति ज्योतिषशास्त्रम् उदीरितम्। केरलिः इत्यस्य होरास्कन्धे शकुनस्य च संहितास्कन्धेऽन्तर्भावो भवत्यतः मुख्यतः ज्योतिषशास्त्रस्य सिद्धान्त होरा संहितेति त्रयः स्कन्धाः सन्ति। ज्योतिषशास्त्रस्य महत्त्वं वेदस्य षडस्वङ्गेषु ज्योतिषशास्त्रस्य महत्त्वपूर्णं स्थानमस्ति। मुनिलब्धेन स्ववेदाङ्गज्योतिषे कथितं यन्मयूराणां शिखा नागानाञ्च मणयो यथा मूर्धनि स्थिता भवन्ति तथा वेदाङ्गशास्त्राणां मध्ये ज्योतिषशास्त्रं मूर्धनि संस्थितं वर्तते। यथोक्तं यथा शिखा मयूराणां नागानां मणयो यथा तद्वद् वेदाङ्गशास्त्राणां ज्योतिषं मूर्धनि संस्थितम्। ज्योतिषशास्त्रमिदं लोकव्यवहारोपयोगित्वेन ग्रहगति कालावस्थितिज्ञापकत्वेन श्रौत स्मार्त विविधकर्मसम्पादकत्वेन निमित्तक मुहूर्तादिकथनेन जातकानां शुभाशुभफलादेशेन सर्वदा सर्वथा चोपकरोति। अतः नारदमुनिनास्य शास्त्रस्य महत्त्वं प्रतिपादयता कथितं यज्ञाध्ययनसंक्रान्ति ग्रहषोडशकर्मणां प्रयोजनञ्च विज्ञेयं तत्तत्काल विनिर्णयात् विनीतदखिलं श्रौतं स्मार्तं कर्म न सिद्ध्यति तस्माज्जगद्धितायेदं ब्रह्मणा रचितं पुरा तं विलोक्याथ तत्सूनुर्नारदो मुनिसत्तमः उक्त्वा स्कन्धद्वयं पूर्वं संहितास्कन्धमुत्तमं वक्षे शुभाशुभफलज्ञप्तये देहधारिणां होरास्कन्धस्य शास्त्रस्य व्यवहारसिद्धये। भास्कराचार्येण वेदस्य षडस्वङ्गेषु ज्योतिषशास्त्रस्य मुख्यतां प्रतिपादयन् कथितं वेदश्चक्षुः किलेदं स्मृतं ज्योतिषं मुख्यता चाङ्गमध्ये स्थितेनोच्यते संयुतोऽपीतरैकरणनासादिभिश्चक्षुषाङ्गेन हीनो न किञ्चित्करः तस्माद्विजैरध्ययनीयमेतत् पुण्यं रहस्यं परमं च तत्त्वं यो ज्योतिषं वेत्ति नरः सम्यग् धर्मार्थकामान् लभते यशश्च। कथनेनानेन स्पष्टमिदं यद् यतो हि वेदस्य षडस्वङ्गेषु ज्योतिषशास्त्रं चक्षुस्वरूपं वर्तते अतो यथा हि कर्णनासादिभिरङ्गैः संयुतोऽपि नरश्चक्षुषाङ्गेन हीनो किञ्चित् करस्तद्वदेव स्थितिः ज्योतिषशास्त्रहीनस्य मनुष्यस्य भवति। यः सम्यक्तया ज्योतिषशास्त्रस्य वेत्ता भवति स धर्मार्थकामान् लोके यशश्च प्राप्नोति। अतः मनुष्यस्य सर्वविध व्यवहारोपयोगित्वेन ज्योतिषशास्त्रस्य शास्त्रीयविद्यासु महत्त्वपूर्णं स्थानमस्ति। आचार्यवराहमिहिरस्य व्यक्तित्वं कर्तृत्वं च आचार्यवराहमिहिरेण स्वकाले ज्योतिषशास्त्रस्योपजीव्यग्रन्थानाम् आलोडनं विधाय ज्योतिषशास्त्रस्य त्रिषु स्कन्धेषु विभाजनं कृतं। प्राचीनाचार्येषु वराहमिहिर एव एतादृगाचार्योऽस्ति यस्य सिद्धान्त होरा संहितेति त्रिषु स्कन्धेषु कालजैनः कृतयः सन्ति। वराहमिहिरेण बृहज्जातकस्योपसंहाराध्याये स्वजन्मस्थानादीनां स्पष्टोल्लेखः कृतः। यथा आदित्यदासतनयस्तदवाप्तबोधः कापित्थके सवित्रिलब्धप्रसादः आवन्तिको मुनिमतान्यवलोक्य सम्यग् घोरां वराहमिहिरो रुचिराञ्चकार। अनेनान्तः साक्ष्यप्रमाणेन स्पष्टं यद् वराहमिहिरस्य पितॄणाम् आदित्यदास आसीत्। स्वपितुः सकाशादेव तेन ज्ञानमवाप्तम्। अवन्तेः कपित्थसंज्ञके ग्रामे जन्मलब्धं किन्तु जन्मसंयोनुमानगम्य एव वर्तते। डॉक्टर नेमिचन्द्रशास्त्रिणा विरचिते भारतीयज्योतिषग्रन्थे वराहमिहिरस्य पञ्चसिद्धान्तिका बृहत्संहिता बृहज्जातकं लघुजातकं विवाहपटलः योगयात्रा समाससंहिता चैताः सप्तकृतयः प्रतिपादिताः।
सम्पूर्णानंद संस्कृत विश्वविद्यालयतः प्रकाशितायां भट्टोत्पलविवृत्तिसहितायां बृहत्संहितायां द्वितीयसंस्करणे प्रथमसंस्करणस्यावतारिकायां वराहमिहिरस्य पञ्चसिद्धान्तिका बृहज्जातकं लघुज्जातकं योगयात्रा विवाहपटलः बृहत्संहिता समाजसंहिता जातकारणवः विवाहखण्डः ढिकनिकयात्रा ग्रहमण्डलफलं पञ्चपक्षी दिक्किनीयात्रा इति त्रयोदशकृतयः प्रतिपादिताः। किन्त्वद्यत्वे वराहमिहिरस्य करणग्रन्थः पञ्चसिद्धान्तिका संहिताग्रन्थः बृहत्संहिता राज्ञां युद्धमुहूर्तविषयकः संहितास्कन्धस्य मुहूर्तशास्त्रान्तर्गतग्रन्थः योगयात्रा बृहज्जातक लघुजातकेति होराग्रन्थौ तथा प्रश्नग्रन्थः दैवज्ञवल्लभेति ग्रन्थाः प्रकाशिताः उपलभ्यन्ते। यद्यपि ज्योतिषशास्त्रस्येतिहासग्रन्थेषु दैवज्ञवल्लभायाः कुत्रापि चर्चा नोपलभ्यते, किन्त्वद्यत्वे दैवज्ञवल्लभा रञ्जन पब्लिकेशन्स् नवदेहलीतः अस्मद्गुरुवर्याणां डॉक्टर सुखदेव चतुर्वेदीनां हिन्दीव्याख्या युतोपलभ्यते। वराहमिहिरस्य जन्मकालस्य विषये स्पष्टप्रमाणं नोपलभ्यते, किन्तु श्रीशङ्करबालकृष्णदीक्षितस्य मराठीपुस्तकस्य श्रीशिवनाथझारखण्डिना हिन्दीभाषायामनूदिते भारतीयज्योतिषसंज्ञके ग्रन्थे वराहमिहिरस्य देहान्तविषये प्रचलितवाक्यम् उद्धृतम्। 9,500 वराहमिहिराचार्यो दिवङ्गतः। तत्रैव प्रतिपादितं वर्तते यद् वेवरस्य ग्रन्थे 93,102 पृष्ठाङ्के ब्रह्मगुप्तस्य टीकाकारस्य आमराजस्य मतानुसारेण वराहमिहिरस्य मृत्युः 9,500 शके कथितः। तेन आमराजस्य वचनं न लिखितं, संभाव्यते यद् उपर्युक्तवचनं तस्यैव वर्तते। श्रीशङ्करबालकृष्णदीक्षितेन वराहमिहिरस्य देहान्तविषये 9,500 प्रचलितवाक्यमिदं नानासंशयग्रस्तं कथितम्। तेन प्रतिपादितं यदेतदपेक्षया वराहमिहिरस्य कालनिर्धारणार्थं पञ्चसिद्धान्तिकायां 27,400 संख्यकशको गणितारम्भकालिकशको यत्कथितस्तदन्तः साक्ष्यत्वेनाधिकशुद्धः सिद्ध्यति। श्रीशङ्करबालकृष्णदीक्षितेन प्रतिपादितं यत् पञ्चसिद्धान्तिकायाः गणितारम्भशके वराहमिहिरस्यायुः 15-16 वर्षासन्नम् अवश्यमेव वर्तत। किन्त्वेतावन्मिते अल्पे वयसि सिद्धान्तग्रन्थस्य प्रणयनम् असम्भवं प्रतिभाति। अतः ममाभिमतं वर्तते यदि पञ्चसिद्धान्तिकाया गणितारम्भे वराहमिहिरस्यायुर्विंशति वर्षासन्नः कल्प्यते, तदा ख्रैष्टाब्दानुसारेण पञ्चसिद्धान्तिकाया गणितारम्भकालः 5,500 संख्यकः ख्रैष्टाब्दः, वराहमिहिरस्य जन्मकालश्च पञ्चमशताब्द्यां नवमदशकासन्नः, तस्यायुश्च शतायुश्च यदि कल्प्यते, तदा तस्य देहान्तकालः षष्ठशताब्द्यां नवमदशकासन्नः समायाति। एषः कालश्च वराहमिहिरस्य देहान्तविषये प्रचलितवाक्यासन्नः 87,500 संख्यकः ख्रैष्टाब्दः सिद्ध्यति। बृहत्संहितायाम् उपनयनाध्याये वराहमिहिरेण स्वरचनाविषये प्रतिपादितं वक्रानुवक्रास्तमयोदयाद्यास्ताराग्रहाणां करणे मयोक्ताः होरागतं विस्तरतश्च जन्म यात्राविवाहैः सह पूर्वमुक्तम्। अनेनान्तः साक्ष्यप्रमाणेन स्पष्टं यद् वराहमिहिरेण सर्वप्रथमं करणग्रन्थस्य पञ्चसिद्धान्तिकाया रचना कृता, तदनन्तरञ्च बृहज्जातकस्य लघुजातकस्य योगयात्रायाः विवाहपटलस्य दैवज्ञवल्लभायाः अन्ते च बृहत्संहिताया रचना कृता स्यात्। अत्र वराहमिहिरस्य कृतिषु प्रख्यातकृतीनां पञ्चसिद्धान्तिका बृहत्संहिता बृहज्जातकं लघुजातकं योगयात्रा दैवज्ञवल्लभा इत्येतेषां विशिष्टमाख्यानं विधीयते। पञ्चसिद्धान्तिका सिद्धान्तस्कन्धे पञ्चसिद्धान्तिका वराहमिहिरस्य प्रथमा विशिष्टा च रचना वर्तते। मुम्बय्यां बॉम्बे रेजिडेन्सी इत्याख्ये ग्रन्थागारे संस्कृतपाण्डुलिपिषु पुरातत्त्वज्ञेन प्रोफेसर् जी बुल्लर् महोदयेन पञ्चसिद्धान्तिकाया अशुद्धप्रतिद्वयम् उपलब्धम्।
अनयोः संशोधनं विधाय महामहोपाध्याय श्री सुधाकर द्विवेदिनः प्रकाशिकोपपत्त्यायुक्तं प्रोफेसर जी थीबो महोदयस्याङ्ग्लभाषानुवादेन सहितञ्च प्रथमं संस्करणम् एकोननवत्युत्तराष्टादशशतसङ्ख्यके ख्रीष्टाब्दे द्वितीयं संस्करणञ्च अष्टषष्ट्युत्तरैकोनविंशतिशततमे ख्रीष्टाब्दे वाराणसीतः प्रकाशितम्। पंचसिद्धान्तिकायाः प्रस्तावनायां प्रोफेसर जी थीबो महोदयेन प्रतिद्वयस्यात्यधिक समयपर्यन्तं प्रयोगार्थं मुम्बै सर्वकारस्य ग्रन्थागारस्य प्रभारिणः प्रोफेसर आर जी भण्डाकर महोदयस्य प्रोफेसर जी बुल्लर महोदयस्य च आभारप्रदर्शनं कृतम्। पंचसिद्धान्तिकायां सूर्य वसिष्ठ पितृगुरूणां स्मरणपूर्वकं मङ्गलाचरणानन्तरमेव पूर्वाचार्यमतेभ्यो यद्यत् श्रेष्ठं स्फुटबीजयुक्तं ज्योतिषशास्त्रस्य रहस्यं तत्तद् वराहमिहिरेण सम्पूर्णरूपेण वक्तुं प्रतिज्ञातं। यथा पूर्वाचार्यमतेभ्यो यद्यत् श्रेष्ठं लघुस्फुटं बीजं तत्तद्दिहा विकलं रहस्यम् अभ्युद्यतो वक्तुं वराहमिहिरेण पंचसिद्धान्तिकायां पंचसिद्धान्तानां तथ्यातथ्यविवेचनपूर्वकं सूर्यग्रहणगणितं चन्द्रग्रहणस्य दिक् स्थितिः विमर्दः करणप्रमाणं कालश्च ग्रहणाग्रहणस्थितिः ताराग्रहाणां संयोगः देशान्तरसाधनं सममण्डलं चन्द्रोदयः छेद्यकविधिना यन्त्राणि शङ्कोष्ठाया अक्षज्यालम्बज्यापक्रमाद्युपकरणानि इत्येते विषयाः वैशिष्ट्येन प्रतिपादिताः। यथोक्तं तेन पंचसिद्धान्तिकायां यत्तत्परं रहस्यं भ्रमति मतिर्यत्र तन्त्रकाराणां तदहम् अपहाय मत्सरमस्मिन् वक्षे ग्रहं भानुः दिक्स्थिते विमर्द कर्ण प्रमाणवेला ग्रहाग्रहाबिन्दोः ताराग्रहसंयोगं देशान्तरसाधनं चास्मिन् सममण्डलचन्द्रोदययन्त्रछेद्यानि शाङ्कवच्छाया उपकरणाद्यक्षज्यावलम्बकापक्रमाद्यानि। वराहमिहिरेण पंचसिद्धान्तिकायां षोडशाध्याये दृक्सिद्ध्यर्थं सूर्यसिद्धान्तोक्त भौमादि मध्यमग्रहेषु बीजसंस्कारः कृतः। तत्र मध्यमभौमे प्रतिवर्षं 17 विकला योजनीयाः, मध्यमगुरौ 10 विकला वियोजनीयाः, मध्यमशनौ 7.5 विकला योजनीयाः, मध्यमशुक्रे 45 विकला वियोजनीयाः, मध्यमबुधे 100 विकला योजनीयाः, मध्यमगुरौ 14 विकला अर्थात् 20 कलोत्तर 23 कला वियोजनीयाः। यथा चोक्तं क्षेप्यः स्वरेन्दुविकलः प्रतिवर्षं मध्यमक्षितिजे 10 गुरोर्विशोध्यः, शनैश्चरे 7.5 पंचाब्धयो विशोध्यः, सिते बुधे खाश्विचन्द्रयुतः, खवेदेन्दुविकलिकाः शोध्याः सूर्यपूजितस्य मध्यात् स्युः। बृहत्संहिता संहितास्कन्धे वराहमिहिरस्य बृहत्संहिता अद्वितीया कृतिर्वर्तते। सम्पूर्णानन्द संस्कृत विश्वविद्यालयतः प्रकाशितायां भट्टोत्पलविवृत्तिसंहितायां बृहत्संहितायां षडुत्तरशतसङ्ख्याकाध्यायाः सन्ति। तत्र प्रथमसंस्करणस्यावतारिकायां प्रतिपादितं यत् कस्मिंश्चित् पुस्तके सप्तोत्तरशतसङ्ख्याकाध्यायाः सन्ति। तत्र वि सुब्रह्मण्यशास्त्रिणां मतेन आचार्यप्रणीताः शतसङ्ख्याकाः अध्याया एव सन्ति। अन्ये सप्ताध्यायाः प्रक्षिप्ताः सन्ति। येषां मते वातचक्रं रजोलक्षणम् अङ्गविद्या पिटकाध्यायः विवाहपटलः नक्षत्रजातकं शास्त्रानुक्रमणी इत्येते अध्यायाः आचार्यप्रणीता न सन्ति। परं येषाम् आचार्यप्रणयनाभावे किमपि सबलं कारणं न दर्शितं। वराहमिहिरेण बृहत्संहितायाम् उपनयनाध्याये प्रतिज्ञातं यत् तत्पूर्वं प्रथममुनिना ब्रह्मणा विरचित विस्तृतसंहिताग्रन्थस्यार्थम् अवलोक्याहं नातिलघु नातिविपुलरचनाभिरर्थात् मध्यमरचनाभिः स्पष्टमभिधातुं प्रवृत्तोऽस्मि। प्रथममुनिकथितमवितथम् अवलोक्य ग्रन्थविस्तरस्यार्थं नातिलघु विपुलरचनाभिरुद्यतः स्पष्टमभिधातुं
मुनिविरचितस्य स्वरचितस्य च शास्त्रस्य साम्यत्वं प्रदर्शयन् वराहमिहिरः कथयति। मुनिविरचितमिदम् इति यच्चिरन्तनं साधुनमनुग्रथितं तुल्येऽर्थे क्षरभेदादमन्त्रके का विशेषोक्तिः। क्षितितनयदिवसवारो न शुभकृत् इति यदि पितामहः प्रोक्ते क्वच दिनमनिष्टम् इति वा कोऽत्र विशेषो नृदिव्यकृतेः। वराहमिहिरस्याशयो वर्तते यच्छास्त्रं ब्रह्मादिभिर्मुनिभिर्विरचितं तदेव श्रेष्ठं तथा मनुष्यैर्विरचितं शोभनं न भवतीत्याशङ्क्यते चेत् तदा तुल्येऽर्थे क्षरभेदात् मन्त्ररहिते का विशेषोक्तिर्भवति। यदि ब्रह्मणा प्रोक्ते क्षितितनयदिवसवारो न शुभकृत् इत्यस्य स्थाने क्वच दिनमनिष्टम् इति प्रोच्यते तदा मनुष्यरचिते शास्त्रे देवरचिते शास्त्रे च तुल्यार्थे को विशेषः। अतः ब्रह्मादि मुनिभिर्विनिर्मित ग्रन्थविस्तरं विलोक्य समासेन बृहत्संहितायाः रचनार्थं वराहमिहिरेण उत्साहः कृतः। यथोक्तं तेन आब्रह्मादि विनिःसृतम् आलोक्य ग्रन्थविस्तरं क्रमशः क्रियमाणकमैवैतत् समासतो ममोत्साहः। दैवज्ञस्य विविधलक्षणेषु वराहमिहिरेण प्रतिपादितं यद्दैवज्ञः सिद्धान्तस्य सर्वविधाभिज्ञो भवितव्यः। अस्य तेन कथितं यद्यस्य दैवज्ञस्य तन्त्रं सुपरिज्ञातं स्यात् होरार्थश्च सुरूढो भवेत् तस्यादेष्टुर्वाणी कदापि निष्फला न भवति। यथा तन्त्रे सुपरिज्ञाते लग्ने छायाम्बुयन्त्रसंविदिते होरार्थे च सुरूढे नादेष्टुर्भारती वन्ध्या। वराहमिहिरेण बृहत्संहितायां प्रतिपादितं यद्दैवज्ञः होराशास्त्रस्य प्रतिपादनीयानां सर्वेषां विषयाणां ज्ञाता भवितव्यः। यस्य दैवज्ञस्य भगणज्ञानेन सहितं स्कन्धत्रयं लोके प्रसारितमिव बुद्धौ चित्रितमिव हृदये निषिक्तमिव भवति तस्यादेशः कदापि निष्फला न भवन्ति। जगति प्रसारितमिव लिखितमिव मतौ निषिक्तमिव हृदये शास्त्रं यस्य स भगणं नादेशा निष्फलास्तस्य। अथ च वराहमिहिरेण संहिता निःशेष ज्ञाततत्त्वार्थः देवस्यार्थात् प्राक्तनकर्मविपाकस्य शुभाशुभस्य चिन्तको दैवज्ञः कथितः। यथा संहितापारगश्च दैवचिन्तको भवति। अथ च देशकालदैवज्ञस्य प्रशंसायां वराहमिहिरेण कथितं न तत्सहस्रं करिणां वाजिनां च चतुर्गुणं क्रोधिदेशकालज्ञो यथैको दैवचिन्तकः। सहस्रसङ्ख्याकाः हस्तिनः चतुःसहस्रसङ्ख्याकाः अश्वाश्च तत्कार्यं न कुर्वन्ति यथा त्रिस्कन्धदेशकालज्ञो दैवज्ञः करोति। अनेन प्रकारेण वराहमिहिरेण दैवज्ञस्य लक्षणप्रतिपादनपूर्वकं येषां संहितापदार्थानां ब्रह्मादिभिर्मुनिभिर्विस्तरेण प्रतिपादनं कृतं ते समासेन बृहत्संहितायां प्रतिपादितः। वराहमिहिरात् पश्चात् एतादृशः संहिताशास्त्रस्य सम्पूर्णविषयकः ग्रन्थो न विनिर्मितः। योगयात्रा। वराहमिहिरेण यात्रायां तु तिथि दिवस करण नक्षत्र मुहूर्त विलग्न योगदेहस्पन्दन परदुर्गोपलम्भोपायश्चेत्युक्तं चाचार्यैः इति सांवत्सत्र सूत्राध्यायस्याष्टादशतमे सूत्रे युद्धयात्रायां यात्राभेदानां ज्ञातुं दैवज्ञस्य लक्षणं यत् प्रतिपादितं तदनुसारं योगयात्रायां षोडशाध्यायेषु युद्धयात्राभेदानां साङ्गोपाङ्गं विवेचनं कृतं। बृहज्जातकम्। बृहज्जातकं वराहमिहिरस्य होरास्कन्धस्य विशिष्टकृतिर्वर्तते। पूर्वशास्त्रेष्वस्य गुणवत्वं सारत्वञ्च प्रदर्शयन् वराहमिहिरः कथयति यदेतत् पटुधियां होराफलज्ञानार्थं होरातन्त्रमहारणोपप्रतरणे भग्नोद्यमानां शास्त्रप्लवस्वरूपं वर्तते। यथा भूयोभिः पटुबुद्धिभिः पटुधियां होराफलज्ञप्तये शब्दन्यायसमन्वितेषु बहुशः शास्त्रेषु दृष्टेष्वपि होरातन्त्रमहारणोपप्रतरणे भग्नोद्यमानामहं स्वल्पं वृत्तविचित्रमर्थबहुलं शास्त्रप्लवं प्रारभे। बृहज्जातके होराशब्दस्य व्युत्पत्तिं कुर्वन् वराहमिहिरः कथयति होरेत्यहोरा विकल्पमेके वाञ्छन्ति पूर्वापरवर्णलोपात् कर्मार्जितं पूर्वभवे सदादि यत्तस्य पक्तिं समभिव्यनक्ति। अर्थात् अहोरात्र शब्दस्य पूर्ववर्णस्य अकारस्य तथा अपरवर्णस्य त्रकारस्य च लोपे कृते होरा शब्दो व्युत्पद्यते।
होराशास्त्रं ह्येतत् प्राग्जन्मनि यत् शुभाशुभं कर्मार्जितं तस्य परिपाकं व्यञ्जयति। वैदिकदर्शनस्य कर्मवादसिद्धान्तानुसारेण कर्म त्रिविधं कथितं सञ्चितकर्म, प्रारब्धकर्म, क्रियमाणकर्म चेति। वराहमिहिरेण बृहज्जातकस्याष्टाध्यायेषु त्रिविधकर्मणः फलकथनस्य विविधविधः प्रतिपादितः। बृहज्जातके राशिभेदोऽध्यायः, ग्रहयोनिप्रभेदोऽध्यायः, वियोनिजन्माध्यायः, निषेकाध्यायः, जन्मविधिर्नामाध्यायः, अरिष्टाध्यायः, आयुर्दायाध्यायः, दशान्तरदशाध्यायः, अष्टकवर्गाध्यायः, कर्माजीवाध्यायः, राजयोगाध्यायः, नाभसयोगाध्यायः, चान्द्रयोगाध्यायः, द्विग्रहयोगाध्यायः, प्रवर्ज्यायोगाध्यायः, ऋक्षशीलाध्यायः, चन्द्रशीलाध्यायः, राशिशीलाध्यायः, दृष्टिफलाध्यायः, भावाध्यायः, आश्रययोगाध्यायः, प्रकीर्णाध्यायः, अनिष्टाध्यायः, श्रीजातकाध्यायः, नैर्याणिकाध्यायः, नष्टजातकाध्यायः, द्रेष्काणाध्यायः, उपसंहाराध्यायश्चेत्यष्टाविंशति अध्यायाः सन्ति। लघुजातकम् वराहमिहिरस्य लघुजातकं बृहज्जातकस्य लघुस्वरूपं सारस्वरूपं च वर्तते। अस्मिन् ग्रन्थे राशिबलाध्यायः, ग्रहबलाध्यायः, ग्रहमैत्रीविचाराध्यायः, ग्रहस्वरूपाध्यायः, आधानाध्यायः, सूतिकाध्यायः, अरिष्टाध्यायः, अरिष्टभङ्गाध्यायः, आयुर्दायाध्यायः, दशान्तरदशाध्यायः, अष्टकवर्गाध्यायः, प्रकीर्णाध्यायः, नाभसयोगाध्यायः, स्त्रीजातकाध्यायः, निर्याणाध्यायः, नष्टजातकाध्यायश्चेति षोडशाध्यायेषु होराशास्त्रस्य प्रमुखविषयाः सारस्वरूपेण सरलया भाषया प्रतिपादिताः सन्ति। यथा च ग्रन्थारम्भप्रयोजने लघुजातकस्यादावेव कथितं होराशास्त्रं वृत्तैर्मया निबद्धं निरीक्ष्यशास्त्राणि यत् तस्याप्यार्याभिः सारमहं सम्प्रवक्ष्यामि। दैवज्ञवल्लभा भारतीयज्योतिषशास्त्रस्यैतिहासिकग्रन्थेषु वराहमिहिरस्य प्रश्नग्रन्थस्य दैवज्ञवल्लभाया उल्लेखो नास्ति। दैवज्ञवल्लभाया व्याख्याकारैः गुरुवर्यैः डॉक्टर सुखदेवचतुर्वेदी महोदयैः प्राक्कथने कथितं यन मम मित्रेण 677–319 ख्रीष्टाब्दे मह्यं दैवज्ञवल्लभा प्रदत्ता। अस्य ग्रन्थस्य मङ्गलाचरणे तथा लग्नचिन्ताध्यायस्यान्ते श्लोकद्वये वराहमिहिरस्य नामोल्लिखितत्वाद्दैतैरन्तःसाक्ष्यैः दैवज्ञवल्लभा वराहमिहिरविरचितः प्रश्नग्रन्थो वर्तत इति निश्चेतुं शक्यते। यथा हि दैवज्ञवल्लभायाः मङ्गलाचरणं नत्वोद्गिरन्तमनलं भैरवम् अद्वैतमीश्वरं नृहरिं वराहेणैषा क्रियते प्रश्ने दैवज्ञवल्लभा रचना। दैवज्ञवल्लभायां प्रथमे प्रश्नावताराध्याये फलकथनस्य प्रकारोऽयं प्रतिपादितो यद् ग्रहाणां दीप्तादिदशावस्थानां भावफलस्य च सम्यक्तया विचारं विधाय यदि प्रश्नस्य शुभाशुभफलकथनं विधीयते तदा तत्फलमन्यथा न भवति। यथा दीप्ताद्यं दशभेदं व्योमच्चराणां निरूप्यभावफलं पृष्टो यद्यत् कथयति शुभाशुभं तत्तदन्यथा नोक्तम्। अथ च दैवज्ञवल्लभायां प्रतिपादितं यत् प्रश्नाक्षरैः प्रश्नलग्नेन बाह्यस्थितैः शकुनैश्च प्रष्टुः शुभाशुभफलं विज्ञाय दैवविदा तत्कालजं फलं कथनीयं। यथा प्रश्नाक्षरैरुदयहेतुभिरुरसद्भिर्बाह्यस्थितैश्च शकुनैरधिगम्य सम्यक् प्रष्टुः शुभं च यदि वाप्यशुभं प्रयत्नात् तत्कालजं तदिह दैवविदाभिधेयम्। दैवज्ञवल्लभायां द्वितीये शुभाशुभाध्याये कथितं यदि प्रश्नलग्ने शीर्षोदयराशिः मिथुन, सिंह, कन्या, तुला, वृश्चिक, कुंभ राशिष्वन्यतमराशिः शुभग्रहराशिः शुभग्रहयुतिर्वा भवेत् तदा प्रष्टुः प्रश्नस्य शुभं फलं भवति। यद्येतद्विपरीतं प्रश्नलग्ने पृष्ठोदयराशिः मेष, वृष, कर्क, धनु, मकरराशिष्वन्यतमराशिः पापग्रहराशिः पापग्रहयुतिर्वा भवेत् तदा
प्रश्नस्याशुभं फलं तथा मिश्रितस्थितौ शुभाशुभ ग्रहबलाधिक्ये फलं कथनीयं यथा मूर्धोदये सौम्यविलग्नगे वा लग्नेऽपि वा सौम्ययुते शुभं स्यात् अतोऽन्यथात्वे तु तदन्यथात्वं मिश्रं विमिश्रैरधिकं बलाढ्यैः। अनेन प्रकारेण दैवज्ञवल्लभायाः पञ्चदशाध्यायेषु विभिन्नप्रश्नानां विविधप्रकाराः प्रतिपादिताः। दैवज्ञवल्लभाया अन्तिमे लग्नचिन्ताध्याये दैवज्ञवल्लभायाः प्रशंसां कुर्वन् वराहमिहिरः कथयति यथा दृष्टफलाप्त्यै शास्त्रं हृदये निधाय मिहिरस्य दैवज्ञवल्लभाख्यं दृष्ट्वा प्रश्नं वदेत् तज्ञः। लग्नचिन्ताध्यायस्यान्ते स्वपितुरादित्यदासस्य स्वकुलेशसूर्यस्य च स्मरणपूर्वकं स्वपूर्वमुनीनां मतान्यवलोक्य एतां दैवज्ञवल्लभां वराहमिहिरो कृतवानिति कृतज्ञताज्ञापनपूर्वकम् उपसंहृतवान्। यथा आदित्यदासतनयस्तदवाप्तबोधः कापित्थलः सवित्रिलब्धवरप्रसादः आवन्तिको मुनिमतान्यवलोक्य यत्नाद्देतां वराहमिहिरो रचयांचकार। अनेन प्रकारेण मङ्गलाचरणस्योत्तरार्धेन वराहेण ईशा क्रियते प्रश्ने दैवज्ञवल्लभा रचना अथ च लग्नचिन्ताध्यायस्योपर्युक्तश्लोकद्वयेन सिद्ध्यति यत् दैवज्ञवल्लभा वराहमिहिरेणैव रचिता। अत्र च प्रश्नशास्त्रस्य प्रमुखाः सिद्धान्ताः प्रतिपादिताः सन्ति। वैदिककालादेव वेद ब्राह्मण आरण्यकोपनिषदादिग्रन्थेषु ज्योतिषशास्त्रस्य संहितारूपेण प्रवर्तनं जातं। सूर्यपितामहव्यासादिभिराचार्यैः ज्योतिषशास्त्रमिदं पृथग्रूपेण संरक्षितं। तत्पश्चात् तत्परवर्तिभिः वराहमिहिरादि आचार्यैः ज्योतिषशास्त्रं त्रिस्कन्धात्मकं पञ्चस्कन्धात्मकं वा कथितं। सर्वप्रथमं प्रस्तावनायां मया प्रतिपादितं यत् ज्योतिषशास्त्रस्य संवर्धनार्थम् अस्माकं प्राचीनाचार्यैः किं किं विशिष्टं योगदानं कृतं। तदनन्तरं ज्योतिषशास्त्रस्य वैशिष्ट्यं प्रतिपादयन् ज्योतिषशास्त्रस्य प्रवर्तकेषु वराहमिहिरस्य व्यक्तित्वं कर्तृत्वं च प्रतिपाद्य तस्य सिद्धान्तग्रन्थस्य पञ्चसिद्धान्तिकायाः संहिताग्रन्थस्य बृहत्संहितायाः युद्धमुहूर्तग्रन्थस्य योगयात्रायाः होराग्रन्थयोः बृहज्जातकलघुजातकयोः प्रश्नशास्त्रग्रन्थस्य दैवज्ञवल्लभायाः प्रतिपादनीयविषयाणां प्रतिपादनं कृतम्। अनेन प्रकारेण सिद्धमिदं यत् ज्योतिषशास्त्रस्य प्रवर्तकेषु वराहमिहिर एव एतादृशः आचार्यः आसीत् यस्य सिद्धान्त होरा संहितेति त्रिषु स्कन्धेषु विशिष्टाः कृतयः सन्ति। धन्यवादः।